श्रीः श्रीमते रामानुजाय नमः श्रीमते निगमान्तमहादेशिकाय नमः श्रीमन्निगमान्तमहादेशिकैः अनुगृहीतश्रीगरुडदण्डकः श्रीरङ्गरामानुजमहादेशिकाय नमः श्रीमान्वेङ्कटनातार्यग कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि नमः पन्नगदत्ताय वैकुण्डवसवर्धिनी श्रुति सिन्धुसुधोत्पादमन्थराय गरुद्मते मपन्नघनत्ताय वैकुण्डवसवर्धिने श्रुतिसिन्धुसुधोत्पादमन्थराय गरुद्मते गरुडमखिलवेतनीटातिरूढं द्विषत्पीडनोत्कण्डिता कुण्डवैकुण्डपीठीकृतस्कन्दमीडे स्वनिडगधिप्रीधरुसुकीर्तिस्तनाभोग काडोपकूडस्फुरत्कण्डग व्रादवेदव्यदा वेपमाण द्विजिग्वादिपकल्पविष्पर्य माणस्पटा वाटिकारत्न रोषि चढा राजिनीराजितं गान्धिकल्लोलिनीराजितं जयगरुडसुपर्णदर्विकराहार देवादिपाहारहारिन् देवौकस्पधिक्षिप्त तम्बोलिताराकिना कल्पकल्पान्त वातूलकल्पोदयानल्प वीरायिधोद्यच्चमत्कार दैत्यारिजैत्रत्वजारोहि निर्तारिधोत्कर्ष सङ्घर्षणात्मन् करुत् स सत्यादिमूर्तेन कच्चित् समस्ते नमस्ते पुनस्ते नमः नम इदम जहत्स पर्याय पर्याय निर्यादभक्षनिलास्पालनोत् विचीच विचि च पेटाहतागाधपादाळपाङ्गार संघृतनागेन्द्रपीडा शृणुपा अवभास्वन्नगश्रेणये सण्डतुण्डाय नृत्यभुजङ्गभृभे वज्रिनीतं श्रया दुव्यमद्यात्मविद्या विधेया विधेया भवद्दास्यमापादये दातये दाच्छ मे मनुरदगतभक्षिवक्त्र स्फुरतार कस्तावकचित्रभाणुप्रिया रस्त्रायतां न स्त्रिवर्गभवर्गप्रसूतिः परव्योमदामन्वलद्वेषितलद्बाल किल्यप्रदिज्ञावधिर्न स्थिरां तत्त्वबुद्धिं परां भक्ति तेन जगन्मौलगन्ते मुगुन्ते महानन्ददोक्त्रीं तदिता मुदा कामहीना महीना महीनान्दकक्षत्रिं सत्कणचरणो नरपरिपाटीनवीनकुम्भगणकविष्णुरदण्डकोऽयं विकटयतु विभक्षवागिनी व्यूहं विचित्रसिद्धितः सोऽयं वेङ्कटेशविभक्षिता गरुड्वज दोषाय गीतो गरुडदण्डकः इति श्रीगरुडदण्डकसमाप्तः कवितार्किकसिंहाय कल्याणगुणशालिनी श्रीमते वेङ्कटेशाय कुरवे नमः